अथ पञ्चदशोऽध्यायः वाच एवं कृष्णसखकृष्णो क्रिश्न भ्रात्राराज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकेन हृत्सरोजो हत प्रभः विभुं तमेवाणोद्यायन्नाशक्नोत्प्रतिभाषितुं कृच्छ्रेण संस्तभ्य शुचः पाणिना मृजनित्रयोः परोक्षेण समुन्नप्रणयौत्कण्ट्यकातरः सख्यं मै स्त्रीं सौहृदं च सारत्याधिशु संस्मरन् नृपमग्रजमित्याहबाष्पगद्गदया गिरा अर्जुन उवाच महाराज महाराजहरिणा बन्धुरूपिणा येन मे तेजो देवविस्मापनम् महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्तेन रहितो हेश मृतकप्रोच्यते यथा यत्संश्रयाद्रुपदयेहमुपागतानाम् आज्ञां स्वयंवरमुखे स्मरधुर्मदानां तेजोहृतं खलु हतश्च मत्स्यः सज्जे कृतेन धनुषाधिगता जकृष्णा यत्सन्निधावहमो काण्डवमग्नयेदा इन्द्रं च सामरगणं तरसा विजित्य लब्धा शिल्पमाया दिग्भ्यो हरण्नृपतयो बलिमध्वरे ते यत् तेजसाण्डप शिरोङ् घ्रिमहन्मखार्थे आर्यो णुजस्तव गजायुत सत्त्ववीर्यः तेनाहृता भ्रमतनाथमखाय भूपा यन्मोचितास्तदनयन् बलिमध्वरे ते ्यास्तवाधिमकक्लृतमहाभिषेकशलागिष्टचारुकभरङ्कित वै सभायां स्पुष्टं विकीर्यपदयोपतिताश्रुमुख्या यस्त स्त्रियो कृतहतेशविमुक् केशाः यो नो जुगोपवनमित्यदुरन्तकृच्राद् दुर्वाससोरिविहितादयुताग्रभुग्यः शाकान्नशिष्टमुपयुज्य यतस्त्रिलोकीं तृप्ता सलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिषोलपाणिर्विस्मापि तस्स गिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेण प्राप् तो महीन्द्रभवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिभताय देवाः सेन्द्राश्रितायदनुभावित माजमीढ मीढ तेनाहमद्यमुषितः पुरुषेण भूम्ना यद्बान्धवक् कुरु बलाब्धिमनन्तपारम् एको रथेन ततरेहमतार्यसत्वम् प्रत्याहृतं बहुधनं च मया परेषाम् तेजास्पदं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्णगुरुशल्यचमोष्वदभ्र राजन्यवर्यरथमण्डलमण्डितासु अग्रे चरो मम विभो रथयोतफानाम् आयोर्म् णांसि च दृशा सह ओज आर्च्छत् यद्दोषु मा प्रणिहितं गुरुभीष्मकर्णान् नप्तृतृगर्तशलसैन्धव बाह्लिकाद्यैः पुत्राण्यं होगमहिमानि निरूपितानि हृदासमिवासुराणि सौत्ये वृतः मे यत्पादपद्ममवमभावाय यत्पादपद्म मभवाय भजन्ति भव्याः मां श्रान्तवाहमरयोर्हति नो भुविष्टं न प्राहरण्यदनुभावनिरस्तचित्ताः नर्माण्युदाररुचिरस्मितशोभितानि हे पार्थहेऽर्जुनसखे गुरुनन्दनेति सञ्जल्पितानि नरदेवहृदिस्पृशाणि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य भोजनादि वैक्याद्वयस्य ऋतवाणिति विप्रलब्धः सख्युःसख्येव पितृवत्तन यस्य सर्वं सेहे महान्महितया कुमतेरघं मे सोऽहं नृपेन्द्ररहितपुरुषोत्तमेन सख्याप्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्तैषभस रतो ोऽहं रथीनृपतयो यत आनमन्ति सर्वं क्षणेन तदभुधसदीशरिक्तं भस्मन्हुतं कुहकराद्धमिवोक्तमूष्व्याम् राजं त्वयाभिपृष्टानां सुहृदाम् न सुहृत्पुरे विप्रशापविमूढानां निघ्नतां वारुणीं मदिरां पीत्वा मदोन्मतितच्चितसाम् अजानतामि वान्योन्यं पञ्चावशेषिताः प्रायेणैतद्भगवता ईश्वरस्य विचेष्टितं मितो निघ्नन्ति भूतानि भावयन्ति च यन्मितः जलोकसां जले यद्वन्महान्तो नन्त्यणीयसः दुर्बलान् बलिनो राजन्महान्तो बलिनो मितः एवं बलिष्ठैर्यदुभिर् महद्भिरितरान्विभुः यदून् यदुभिरन्योन्यम् भूभारान् सञ्जहारः देशकालार्तयुक्तानि हृत्तापोपशमाणि च हरन्ति स्मरतश्चित्तम् गोविन्दाभिहितानि मे सुतवच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीत् विमला मतिः वासुदेवानुध्यानम् वासुदेवाङ्ग्र्यनुध्यान परेब्रंहितरंहसा भक्त्या कषायधी शाणोऽर्जुनः गीतं भगवताज्ञानं यद्यत्सङ्ग्राममूर्धनि कालकर्मत्वमोरुद्धं पुनरद्यगमद्विभुः विशोको ब्रह्मसम्पत्या सञ्चिह्नद्वैतसंशयः लीनप्रकृतेनैर्गुण्यात् अलिङ्गत्वादसम्भवः निशं य भगवन्मार्गं संस्थां यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रताप्यनुश्रुत्यधनञ्जयोदितं नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्ति

स्याधिरूपाणि धत्ते जह्याद्यथा नटः भूभारक्षपितो येन जहो तच्चक्कलेवरम् यदा मुकुन्दो भगवाणि मां महीं जहोस्वन्वाश्रवणीयसत्कथः तदाहरे वाप्रतेबुद्धचेतसाम् अधर्महेतुः कलिरन्ववर्तत बुधः पुरे च राष्ट्रे च गृह्ये ततात्मनि विभाव्यलोभाणृतजिह्महिंसनात् धर्मचक्र क्रं गमनाय पर्यथा स्वराट्पौत्रम् विनयिनम् आत्मनः सुसमं गुणैः तोयनी व्यापतिं भूमेर्हभ्यषिञ्चद् गजाह्वये मथुरायां तथा वज्रं षोरसेन ततः प्राजापत्यां निरूप्येष्टेम् अग्ने न विसृज्य तत्र तत्सर्वं दुकुलवलयादिकम् निर्ममो निरहङ्कारः सञ्चिन्नाशेषबन्धनः वाचं जुहावमनसि तत्प्राणयितरिचतं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजोहवेत् त्रित्वे ुत्वाथ पञ्चत्वं तच्चैकवेजुहोन्मुनिः सर्वमात्मन्यजुहवेद् ब्रह्मण्यात्मानमव्यये चैरवासानिराहारो बद्धभाङ्गमुक्तमूर्धजः दर्शयन्नात्मनोरूपं जडोन्मत्तपिशाच्चवत् अनापेक्षमाणो निरगात् अश्रुण्वन् बधीरो यथा उदीचें प्रवीवेशां गतपूर्वा महात्मभिः हृदि ब्रह्मपरं ध्यायन् नावर्तेत यतो गतः सर्वे तमाणो निर्जग्मोर्भ्रातरकृतनिश्चयाः कलीनाधर्ममित्रेण दृष्ट्वा स्पृष्टा भुवि ते साधुकृतसर्वार्थाज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासुर्वैकुण्ठचरणाम्बुजम् तद्ध्यानोद्रिक्तया भक्त्या विशुद्धधीषणा परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुरवापां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेनात् हि विदुरोपे परित्यज्य प्रभासे देहमत्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययो द्रौपदी च तदाज्ञाय पतेनामनपिक्षतां वासुदेवे भगवते हे कान्तमतीरापतम् यः श्रद्धयैत्तद्भगवत्प्रियाणाम् पाण्डोसुतानामिति सम्प्रयाणम् शृणोत्यलम् स्वस्त्ययनम् पवित्रम् लब्ध्वा हरो भक्तिमुपैति सिद्धिम् इति महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पञ्चदशोऽध्यायः